अथ श्री गजानन स्तोत्रम्। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः। व्यासभ्रात्रे सुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्त्रे ते सत्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय घोराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः। ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो। हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति। स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः। कर्णौ सम्पीड्य गणप चरणे शिरसोध्वनिः। मधुरः प्रकृतस्तैस्तु तेन तुष्टो गजाननः। तानुवाच मदीया ये भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा। तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम्। एतादृशं प्रियं मे च नमनं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मुनयः स्वस्थलं ययुः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः। व्यासभ्रात्रे सुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्त्रे ते सत्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय घोराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः। ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो। हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति। स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः। कर्णौ सम्पीड्य गणप चरणे शिरसोध्वनिः। मधुरः प्रकृतस्तैस्तु तेन तुष्टो गजाननः। तानुवाच मदीया ये भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा। तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम्। एतादृशं प्रियं मे च नमनं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मुनयः स्वस्थलं ययुः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः। व्यासभ्रात्रे सुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः।
रजसा सृष्टिकर्त्रे ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय घोराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो। हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः। कर्णौ सम्पीड्य गणप चरणे शिरसोध्वनिः मधुरः प्रकृतस्तैस्तु तेन तुष्टो गजाननः। तानुवाच मदीया ये भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा। तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च नमनं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मुनयः स्वस्थलं ययुः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः। व्यासभ्रात्रे सुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्त्रे ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय घोराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो। हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः। कर्णौ सम्पीड्य गणप चरणे शिरसोध्वनिः मधुरः प्रकृतस्तैस्तु तेन तुष्टो गजाननः। तानुवाच मदीया ये भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा। तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च नमनं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मुनयः स्वस्थलं ययुः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः। व्यासभ्रात्रे सुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्त्रे ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च
शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय घोराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसोध्वनिः मधुरः प्रकृतस्तैस्तु तेन तुष्टो गजाननः तानुवाच मदीया ये भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च नमनं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मुनयः स्वस्थलं ययुः देवर्षय ऊचुः नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः व्यासभ्रात्रे सुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्त्रे ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय घोराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसोध्वनिः मधुरः प्रकृतस्तैस्तु तेन तुष्टो गजाननः तानुवाच मदीया ये भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च नमनं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मुनयः स्वस्थलं ययुः देवर्षय ऊचुः नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः व्यासभ्रात्रे सुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्त्रे ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय घोराय चैकदन्ताय ते नमः
त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसोध्वनिः मधुरः प्रकृतस्तैस्तु तेन तुष्टो गजाननः तानुवाच मदीया ये भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा एभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च नमनं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मुनयः स्वस्थलं ययुः देवर्षय ऊचुः नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः व्यासभ्रात्रे सुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्त्रे ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय घोराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसोध्वनिः मधुरः प्रकृतस्तैस्तु तेन तुष्टो गजाननः तानुवाच मदीया ये भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा एभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च नमनं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मुनयः स्वस्थलं ययुः देवर्षय ऊचुः नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः व्यासभ्रात्रे सुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्त्रे ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय घोराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः
प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसोध्वनिः मधुरः प्रकृतस्तैस्तु तेन तुष्टो गजाननः तानुवाच मदीया ये भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च नमनं नात्र संशयः एवमुक्त्वा स तान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मुनयः स्वस्थलं ययुः देवर्षय ऊचुः नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः व्यासभ्रात्रे सुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्त्रे ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय घोराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसोध्वनिः मधुरः प्रकृतस्तैस्तु तेन तुष्टो गजाननः तानुवाच मदीया ये भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च नमनं नात्र संशयः एवमुक्त्वा स तान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मुनयः स्वस्थलं ययुः देवर्षय ऊचुः नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः व्यासभ्रात्रे सुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्त्रे ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय घोराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणप चरणे शिरसोध्वनिः मधुरः प्रकृतस्तैस्तु तेन तुष्टो गजाननः तानुवाच मदीया ये भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं यथा
तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम्। एतादृशं प्रियं मे च नमनं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मुनयः स्वस्थलं ययुः। इति श्रीमदान्त्ये मौद्गले द्वितीयखण्डे गजासुरवधे गजाननस्तोत्रं सम्पूर्णम्।